ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று மிகவும் முக்கியமான வருடத்திற்கு நான்கே நான்கு முறை மட்டுமே வரும் விஷ்ணுபதி புண்ணிய காலம் சக்தி வாய்ந்த தினம் விஷ்ணு பகவான் பக்தர்களுக்கு அருளை வழங்கும் சொல்லலாம் அப்படிப்பட்ட தினத்தில் நாம் வெங்கடேச பெருமானை பிரார்த்தித்த ஸ்ரீ ஸ்ருங்கேரி ஜகத்குரு ஸ்ரீ நரசிம்ம பாரதி சுவாமிகள் ஏற்றிய ஸ்ரீ வெங்கடேஷ கராவளம்பம் மற்றும் வெற்றியும் மங்களமும் தரவல்ல ஸ்ரீ வெங்கடேஷ விஜய ஸ்தோத்திரம் சொல்லலாம் நேரில் மூழ்கும்

श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष लीलाकटाक्ष परिरक्षित सर्वलोक श्रीवेङ्कटेश मम देही करावलम्बम् श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष परिरक्षित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम् ब्रह्मादिवन्दितपदाम्बुजशङ्खपाणे श्रीमत्सुदर्शनसुशोभितदिव्यहस्तकारुण्यसागरशरण्यसुपुण्यमूर्ते मम देही करावलम्बम् वेदान्तवेद्य पावन परात्पर लोकैकपावन परात्परपापहारिन् मम देहि करावलम्बम् लक्ष्मीपते निगमलक्ष्य निजस्वरूप कामादिदोषपरिहारकबोधदायिन् दैत्यादिमर्दन जनार्दन वासुदेव श्रीवेङ्कटेश मम देहि करावलम्बम् तापत्रयम् हरविभोरभसान्मुरारे संरक्ष मां करुणया सरसीरुहाक्ष मच्चिष्यमित्यनुदिनं परिरक्ष विष्णो मम देहि करावलम्बं श्रीजातरूपणवरत्नलसत् किरीट कस्तूरिकातिलकशोभिललाटदेश राकेन्दुबिम्बवदनाम्बुजवारिजाक्ष श्रीवेङ्कटेश मम देही परिशोबित वन्दारुलोकवरदानवचोविलास रत्नाढ्यहारपरिशोभितकम्बुकण्ट केयूररत्नसुविभासि दिगन्तराल श्रीवेङ्कटेश मम देही करावलम्बं दिव्याङ्गदाङ्कितभुजद्वय मङ्गलात्मन् केयूरभूषण सुशोभितदीर्घबाहो नागेन्द्रकङ्कण करद्वय कामदायिन् मम देहि करावलम्बम् स्वामिन् जगद्धरणवारिधिमध्यमग्न मामुद्धारय कृपया करुणापयोदे लक्ष्मींश्च देहि मम धर्मसमृद्धिहेतुं श्रीवेङ्कटेश मम देहि करावलम्बम् दिव्याङ्गराग परिचर्चित कोमलाङ्ग पीताम्बरावृतततनु तरुणार्कवास परिदान सुपत्तु बन्ध श्रीवेङ्कटेश मम देहि करावलम्बम् सुनिबद्ध कटिप्रदेश, माणि क्यदर्पण सुसन्निभजानुदेश जङ्गाद्वयेन परिमोहित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम् लोकैक पावन सरित् परिशोभिताङ्ग्रे त्वत्पाददर्शनदिने च ममागमीश, र्दं तमश्च सकलं लयमापभूमन् मम देही करावलम्बम् कामादिवैरिनिवहोच्युत मे प्रयातः दारिद्र्यमप्यपगतं सकलं दयालो दीनञ्च मां समवलोक्य दयार्द्रदृष्ट्या मम देहि करावलम्बम् मम देहि करावलम्बम् श्रीवेङ्कटेशपदपङ्कज्पदेन श्रीमन् नृसिंहयतिना रचितं जगत्यां ये तत्पठन्ति पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारेः श्रीवेङ्कटेशपदपङ्कजषट्पदेन श्रीमन्नसिंहयतिना रचितं जगत्यां ये तत्पठन्ति मनुजाः पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारे इति श्रीशृङ्गेरीजगद्गुरुणा श्री स्वामिना रचितं श्रीवेङ्कटेशकरावलम्बस्तोत्रं सम्पूर्णं सुभिक्षतम् मङ्गलतयं तरवल्ल श्रीवेङ्कटेशविजयस्तोत्रं पलम् दैवत दैवत मङ्गल मङ्गल पावन पावन कारण कारण वेङ्कटभूधर मौलिविभूषण माधव देव देवजै भव वारिदसन्निबदेहदयाकर दयाकर शारदनीरजचारुविलोचन देवशिरोमणिपादसरोरुह वेङ्कटशैलपते विजयी भव अञ्जनशैलनिवासनिरञ्जन रञ्जित सर्वजनाञ्जनमेचक मामभिषिञ्च कृपा अमृतशीतलशीकरवर्षिदृशा जगदीश्वर वीतसमाधिकसारगुणाकर केवलसत्त्वतनोपुरुषोत्तम भीमभवार्नवतारणकोविद वेङ्कटशैलपते विजयी भव स्वामी सरोवरतीरमाकृत केलिमकारसलालसमानस सारथपोदनचित् तनिकेतन वेङ्कटशैलपते विजयीभव आयुधभूषण कोटिनिवेशित शङ्करताङ्गजितामत सम्मत श्वेतर दुर्घट सङ्घटनक्षम वेङ्कटशैलपते विजयी भव पङ्कजनानिलया कृतिसौरभ वासित शै... शैलवनोपवनान्तर मन्द्रमकास्वनमङ्गल निर्जर वेङ्कटशैलपते विजयी भव नन्दकुमारक गोकुलपालक गोपवधूवर कृष्णपरात्पर श्रीवसुदेव जन्मभयापः वेङ्कटशैलपते विजयी भव शैशव पातितपातकि पूतन धेनुककेशिमुखासुरसूदन कालियमर्दन कंस निरासक मोहत मोपः कृष्ण जयी भव पालितसङ्गर भागवत प्रिय सारथिताहिततोषपृतासुत पाण्डवदूत पराकृत भूबर पाहि परावरनाथ परायण शातमकासु विभञ्जनपाटव सतृशिरक् करदूषणदूषण श्रीरघुनायक रामरमासक विश्वजनिनहरे विजयीभव राक्षससोदर भीतिनिवारक शारदशीतमयूकमुकाम्बुज रावण वारण दारण केसरि पुङ्गव देव भव काननवाणरवीरवणेचर कुञ्जर सिंहमृगादिषु वत्सल श्रीवरसूरिनिरस्तभवादर वेङ्कटशैलपते विजयीभव वेङ्कटशैलपते विजयीभव वेङ्कटशैलपते विजयीभव वादिसाध्वसकृत्सूरिकथितं स्तवणम् महत् वृषशैलपते श्रेयस्कामो नित्यं पटेत् इति श्रीवेङ्कटेशविजयस्तोत्रं सम्पूर्णं श्रीगुरुभ्यो नमः हरिः ओम्